ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं रं रं जुईं जुईं ख्रीं श्रीं द्रां द्रां ह्रीं ह्रीं द्रावय द्रावय नमो हति भगवते श्रीमते। ॐ ह्रीं क्रौं मं पापं खण्डे खण्डे जहि जहि दह दह पच पच भाजय भाजय। ॐ नमो रं जं जुईं श्रीं हं सं झं वं राया सः क्षां क्षीं ह्रीं ह्रीं द्रौं रं रं रा द्रां द्रीं द्रावय द्रावय नमो हति भगवते श्रीमती ठाठा। अस्माकं श्री श्रीमन् गौरव जैन जी, रजनी जैन जी, नीरू जैन जी एवं संस्थान अवदानं समस्त संयुक्त सपरिवारस्य श्रेष्ठी श्रीमान अभिषेक जैन गुरुजी मवई निवासी नसा परिवार श्रेष्ठ श्रीमान अभिषेक पाल जैन जी सपरिवारस्य समस्त देखने वाले, पढ़ने वाले, सुनने वाले, करने वाले सपरिवारस्य श्रीरस्तु, वृद्धिरस्तु, तुष्टिरस्तु, पुष्टिरस्तु, शांतिरस्तु, क्रांतिरस्तु, कल्याणमस्तु। स्वाहा।